श्री गजानन स्तोत्रम देवर्षय ऊचुः नमस्ते गजवक्त्राय गजानन स्वरूपिणे पराशर सुतायैव वत्सलासु नवे नमः व्यासभ्रात्रे शुकस्यैव पितृव्याय नमो नमः अनादिगणनाथाय स्वानन्दावासिने नमः रजसा सृष्टिकर्ते ते सत्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः स्वसंवेद्याय देवाय योगाय गणपाय च शांतिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायकं विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानस निष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः वक्रतुण्डाय धीराय चैकदन्ताय ते नमः त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो हते दैत्येऽधुना कृत्स्नं जगत्सन्तोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते सम्प्राप्ता विगतज्वराः कर्णौ सम्पीड्य गणपां चरणे शिरसो ध्वनिः मधुरः प्रकृतितस्तेस्तु तेन तुष्टो गजाननः तानुवाच मदीयाय भक्ताः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवदभिर्नमनं यथा तेभ्योऽहं परमप्रीतो दास्यामि मनसि प्सिताम् एतादृशं प्रियं मे च मननं नात्र संशयः एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मनुयः स्वस्थलं ययुः देवर्षय ऊचुः नमस्ते गजवक्त्राय गजानन स्वरूपिणे पराशर सुतायैव वत्सलासु नवे नमः व्यासभ्रात्रे शुकस्यैव पितृव्याय नमो नमः अनादिगणनाथाय स्वानन्दावासिने नमः रजसा सृष्टिकर्ते ते सत्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः स्वसंवेद्याय देवाय योगाय गणपाय च शांतिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायकं विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानस निष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः वक्रतुण्डाय धीराय चैकदन्ताय ते नमः त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो
हते दैत्ये धुना कृत्स्नम् जगत् संतोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति। एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते संप्राप्ता विगतज्वराः कर्णौ संपीड्य गणपां चरणे शिरसो ध्वनिः मधुरः प्रकृतितस्तेस्तु तेन तुष्टो गजाननः। तानुवाच मदीयाय भक्ताः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवदभिर्नमनं यथा तेभ्योऽहं परमप्रीतो दास्यामि मनसि प्सिताम् एतादृशं प्रियं मे च मननं नात्र संशयः। एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवां मनुयः स्वस्थलं ययुः। देवर्षय ऊचुः नमस्ते गजवक्त्राय गजाननस्वरूपिणे पराशरसुतायैव वत्सलासु नवे नमः। व्यासभ्रात्रे शुकस्यैव पितृव्याय नमो नमः। अनादिगणनाथाय स्वानन्दावासिने नमः। रजसा सृष्टिकर्ते ते सत्त्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः। सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः। स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायकं। विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः। वक्रतुण्डाय धीराय चैकदन्ताय ते नमः। त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो। हते दैत्ये धुना कृत्स्नं जगत्संतोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति। एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते संप्राप्ता विगतज्वराः कर्णौ संपीड्य गणपां चरणे शिरसो ध्वनिः मधुरः प्रकृतितस्तेस्तु तेन तुष्टो गजाननः। तानुवाच मदीयाय भक्ताः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवदभिर्नमनं यथा तेभ्योऽहं परमप्रीतो दास्यामि मनसि प्सिताम् एतादृशं प्रियं मे च मननं नात्र संशयः। एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवां मनुयः स्वस्थलं ययुः। देवर्षय ऊचुः नमस्ते गजवक्त्राय गजाननस्वरूपिणे पराशरसुतायैव वत्सलासु नवे नमः। व्यासभ्रात्रे शुकस्यैव पितृव्याय नमो नमः। अनादिगणनाथाय स्वानन्दावासिने नमः। रजसा सृष्टिकर्ते ते
सत्वतः पालकाय वै तमसा सर्व संहरत्रे गणेशाय नमो नमः। सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः। स्वसंवेद्याय देवाय योगाय गणपाय च शांतिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायकं। विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानस निष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः। वक्रतुण्डाय धीराय चैकदन्ताय ते नमः। त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्मांडे मृत्युसंहीनो महाश्चर्यं कृतं विभो। हते दैत्येऽधुना कृत्स्नं जगत्संतोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति। एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते संप्राप्ता विगतज्वराः। कर्णौ संपीड्य गणपां चरणे शिरसो ध्वनिः मधुरः प्रकृतितस्तैस्तु तेन तुष्टो गजाननः। तानुवाच मदीयाय भक्ताः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवदभिर्नमनं यथा तेभ्योऽहं परमप्रीतो दास्यामि मनसीप्सिताम्। एतादृशं प्रियं मे च मननं नात्र संशयः। एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवां मनुयः स्वस्थलं ययुः। देवर्षय ऊचुः नमस्ते गजवक्त्राय गजानन स्वरूपिणे पराशरसुतायैव वत्सलासु नवे नमः। व्यासभ्रात्रे शुकस्यैव पितृव्याय नमो नमः। अनादिगणनाथाय स्वानन्दावासिने नमः। रजसा सृष्टिकर्ते ते सत्वतः पालकाय वै तमसा सर्वसंहरत्रे गणेशाय नमो नमः। सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः। स्वसंवेद्याय देवाय योगाय गणपाय च शांतिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायकं। विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानस निष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः। वक्रतुण्डाय धीराय चैकदन्ताय ते नमः। त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्मांडे मृत्युसंहीनो महाश्चर्यं कृतं विभो। हते दैत्येऽधुना कृत्स्नं जगत्संतोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति। एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते संप्राप्ता विगतज्वराः। कर्णौ संपीड्य गणपां चरणे शिरसो ध्वनिः मधुरः प्रकृतितस्तैस्तु
तेन तुष्टो गजाननः तानुवाच मदीयाये भक्ताः परम भाविताः तैश्च नित्यं प्रकर्तव्यं भवदभिर्नमनं यथा तेभ्योऽहं परम प्रीतो दास्यामि मनसि प्सिताम् एतादृशं प्रियं मे च मननं नात्र संशयः एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादि संयुतः अन्तर्दधे ततो देवा मनुयः स्वस्थलं ययुः देवर्षय ऊचुः नमस्ते गजवक्त्राय गजानन स्वरूपिणे पराशर सुतायैव वत्सलासु नवे नमः व्यासभ्रात्रे शुकस्यैव पितृव्याय नमो नमः अनादिगणनाथाय स्वानन्दावासिने नमः रजसा सृष्टिकर्ते ते सत्त्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायकं विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः वक्रतुण्डाय धीराय चैकदन्ताय ते नमः त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो हते दैत्येऽधुना कृत्स्नं जगत्सन्तोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते सम्प्राप्ता विगतज्वराः कर्णौ सम्पीड्य गणपा चरणे शिरसो ध्वनिः मधुरः प्रकृतितस्तैस्तु तेन तुष्टो गजाननः तानुवाच मदीयाये भक्ताः परम भाविताः तैश्च नित्यं प्रकर्तव्यं भवदभिर्नमनं यथा तेभ्योऽहं परम प्रीतो दास्यामि मनसि प्सिताम् एतादृशं प्रियं मे च मननं नात्र संशयः एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादि संयुतः अन्तर्दधे ततो देवा मनुयः स्वस्थलं ययुः देवर्षय ऊचुः नमस्ते गजवक्त्राय गजानन स्वरूपिणे पराशर सुतायैव वत्सलासु नवे नमः व्यासभ्रात्रे शुकस्यैव पितृव्याय नमो नमः अनादिगणनाथाय स्वानन्दावासिने नमः रजसा सृष्टिकर्ते ते सत्त्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायकं
विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानस निष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः। वक्रतुण्डाय धीराय चैकदन्ताय ते नमः। त्वयायं निहतो दैत्यो गजनामा महाबलः। ब्रह्मांडे मृत्यु संहीनो महाश्चर्यं कृतं विभो। हते दैत्ये धुना कृत्स्नं जगत्संतोषमेष्यति। स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति। एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः। प्रणम्य तूष्णीभावं ते संप्राप्ता विगतज्वराः। कर्णौ संपीड्य गणपां चरणे शिरसो ध्वनिः। मधुरः प्रकृतितस्तेस्तु तेन तुष्टो गजाननः। तानुवाच मदीयाय भक्ताः परमभाविताः। तैश्च नित्यं प्रकर्तव्यं भवदभिर्नमनं यथा। तेभ्योऽहं परमप्रीतो दास्यामि मनसीप्सिताम्। एतादृशं प्रियं मे च मननं नात्र संशयः। एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः। अन्तर्दधे ततो देवा मनुयः स्वस्थलं ययुः। देवर्षय ऊचुः नमस्ते गजवक्त्राय गजानन स्वरूपिणे। पराशरसुतायैव वत्सलासु नवे नमः। व्यासभ्रात्रे शुकस्यैव पितृव्याय नमो नमः। अनादिगणनाथाय स्वानन्दावासिने नमः। रजसा सृष्टिकर्ते ते सत्त्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः। सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः। स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते। ब्रह्मनायकं विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानस निष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः। वक्रतुण्डाय धीराय चैकदन्ताय ते नमः। त्वयायं निहतो दैत्यो गजनामा महाबलः। ब्रह्मांडे मृत्यु संहीनो महाश्चर्यं कृतं विभो। हते दैत्ये धुना कृत्स्नं जगत्संतोषमेष्यति। स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति। एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः। प्रणम्य तूष्णीभावं ते संप्राप्ता विगतज्वराः। कर्णौ संपीड्य गणपां चरणे शिरसो ध्वनिः। मधुरः प्रकृतितस्तेस्तु तेन तुष्टो गजाननः। तानुवाच मदीयाय भक्ताः परमभाविताः। तैश्च नित्यं प्रकर्तव्यं भवदभिर्नमनं यथा। तेभ्योऽहं परमप्रीतो दास्यामि मनसीप्सिताम्। एतादृशं प्रियं मे च मननं नात्र संशयः। एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः।
अंतर दधे ततो देवा मनुयः स्वस्थलं ययुः। देवर्षय ऊचुः नमस्ते गजवक्त्राय गजानन सुरूपिणे पराशर सुतायैव वत्सलासु नवे नमः। व्यासभ्रात्रे शुकस्यैव पितृव्याय नमो नमः। अनादिगणनाथाय स्वानन्दावासिने नमः। रजसा सृष्टिकर्ते ते सत्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः। सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः। स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायकं। विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः। वक्रतुण्डाय धीराय चैकदन्ताय ते नमः। त्वयायं निहतो दैत्यो गजनामा महाबलः। ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो। हते दैत्येऽधुना कृत्स्नं जगत्सन्तोषमेष्यति। स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति। एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते सम्प्राप्ता विगतज्वराः। कर्णौ सम्पीड्य गणपा चरणे शिरसो ध्वनिः। मधुरः प्रकृतितस्तैस्तु तेन तुष्टो गजाननः। तानुवाच मदीयाय भक्ताः परमभाविताः। तैश्च नित्यं प्रकर्तव्यं भवदभिर्नमनं यथा। तेभ्योऽहं परमप्रीतो दास्यामि मनसि प्सिताम्। एतादृशं प्रियं मे च मननं नात्र संशयः। एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवां मनुयः स्वस्थलं ययुः। देवर्षय ऊचुः नमस्ते गजवक्त्राय गजानन सुरूपिणे पराशर सुतायैव वत्सलासु नवे नमः। व्यासभ्रात्रे शुकस्यैव पितृव्याय नमो नमः। अनादिगणनाथाय स्वानन्दावासिने नमः। रजसा सृष्टिकर्ते ते सत्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः। सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः। स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायकं। विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः। वक्रतुण्डाय धीराय चैकदन्ताय ते नमः। त्वयायं निहतो दैत्यो गजनामा महाबलः। ब्रह्माण्डे मृत्युसंहीनो
महाश्चर्यं कृतं विभो हते दैत्ये धुना कृत्स्नं जगत् संतोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति। एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते संप्राप्ता विगतज्वराः कर्णौ संपीड्य गणपां चरणे शिरसोध्वनिः मधुरः प्रकृतितस्तेस्तु तेन तुष्टो गजाननः तानुवाच मदीयाय भक्ताः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवदभिर्नमनं यथा तेभ्योऽहं परमप्रीतो दास्यामि मनसीप्सितां एतादृशं प्रियं मे च मननं नात्र संशयः। एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवां मनुयः स्वस्थलं ययुः। देवर्षय ऊचुः नमस्ते गजवक्त्राय गजानन स्वरूपिणे पराशरसुतायैव वत्सलासु नवे नमः। व्यासभ्रात्रे शुकस्यैव पितृव्याय नमो नमः। अनादिगणनाथाय स्वानन्दावासिने नमः। रजसा सृष्टिकर्ते ते सत्त्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः। सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः। स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायकं विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः। वक्रतुण्डाय धीराय चैकदन्ताय ते नमः। त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो हते दैत्ये धुना कृत्स्नं जगत् संतोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति। एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते संप्राप्ता विगतज्वराः कर्णौ संपीड्य गणपां चरणे शिरसोध्वनिः मधुरः प्रकृतितस्तेस्तु तेन तुष्टो गजाननः तानुवाच मदीयाय भक्ताः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवदभिर्नमनं यथा तेभ्योऽहं परमप्रीतो दास्यामि मनसीप्सितां एतादृशं प्रियं मे च मननं नात्र संशयः। एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवां मनुयः स्वस्थलं ययुः। देवर्षय ऊचुः नमस्ते गजवक्त्राय गजानन स्वरूपिणे पराशरसुतायैव वत्सलासु नवे नमः। व्यासभ्रात्रे शुकस्यैव पितृव्याय नमो नमः। अनादिगणनाथाय स्वानन्दावासिने नमः।
रजसा सृष्टि करते ते सत्वतः पालकाय वै तमसा सर्व संहरत्रे गणेशाय नमो नमः। सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः। स्वसंवेद्याय देवाय योगाय गणपाय च शांति रूपाय तुभ्यं वै नमस्ते ब्रह्मनायकं। विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानस निष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः। वक्रतुण्डाय धीराय चैकदन्ताय ते नमः। त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्मांडे मृत्यु संहीनो महाश्चर्यं कृतं विभो। हते दैत्ये धुना कृत्स्नं जगत् संतोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति। एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते संप्राप्ता विगतज्वराः। कर्णौ संपीड्य गणप चरणे शिरसो ध्वनिः मधुरः प्रकृतितस्तैस्तु तेन तुष्टो गजाननः। तानुवाच मदीयाय भक्ताः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवदभिर्नमनं यथा तेभ्योऽहं परमप्रीतो दास्यामि मनसीप्सिताम्। एतादृशं प्रियं मे च मननं नात्र संशयः। एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवां मनुयः स्वस्थलं ययुः। देवर्षय ऊचुः नमस्ते गजवक्त्राय गजानन स्वरूपिणे पराशरसुतायैव वत्सलासु नवे नमः। व्यासभ्रात्रे शुकस्यैव पितृव्याय नमो नमः। अनादिगणनाथाय स्वानन्दावासिने नमः। रजसा सृष्टिकर्ते ते सत्वतः पालकाय वै तमसा सर्वसंहरत्रे गणेशाय नमो नमः। सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः। स्वसंवेद्याय देवाय योगाय गणपाय च शांतिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायकं। विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानस निष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः। वक्रतुण्डाय धीराय चैकदन्ताय ते नमः। त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्मांडे मृत्यु संहीनो महाश्चर्यं कृतं विभो। हते दैत्ये धुना कृत्स्नं जगत् संतोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति। एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते संप्राप्ता विगतज्वराः। कर्णौ संपीड्य गणप चरणे शिरसो ध्वनिः
मधुरः प्रकृतितस्तेस्तु तेन तुष्टो गजाननः तानुवाच मदीयाय भक्ताः परम भाविताः तैश्च नित्यं प्रकर्तव्यं भवदभिर्नमनं यथा तेभ्योऽहं परम प्रीतो दास्यामि मनसि प्सिताम् एतादृशं प्रियं मे च मननं नात्र संशयः एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मनुयः स्वस्थलं ययुः देवर्षय ऊचुः नमस्ते गजवक्त्राय गजाननस्वरूपिणे पराशरसुतायैव वत्सलासु नवे नमः व्यासभ्रात्रे शुकस्यैव पितृव्याय नमो नमः अनादिगणनाथाय स्वानन्दावासिने नमः रजसा सृष्टिकर्ते ते सत्त्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायकं विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः वक्रतुण्डाय धीराय चैकदन्ताय ते नमः त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो हते दैत्येऽधुना कृत्स्नं जगत्सन्तोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते सम्प्राप्ता विगतज्वराः कर्णौ सम्पीड्य गणपां चरणे शिरसो ध्वनिः मधुरः प्रकृतितस्तेस्तु तेन तुष्टो गजाननः तानुवाच मदीयाय भक्ताः परम भाविताः तैश्च नित्यं प्रकर्तव्यं भवदभिर्नमनं यथा तेभ्योऽहं परम प्रीतो दास्यामि मनसि प्सिताम् एतादृशं प्रियं मे च मननं नात्र संशयः एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मनुयः स्वस्थलं ययुः देवर्षय ऊचुः नमस्ते गजवक्त्राय गजाननस्वरूपिणे पराशरसुतायैव वत्सलासु नवे नमः व्यासभ्रात्रे शुकस्यैव पितृव्याय नमो नमः अनादिगणनाथाय स्वानन्दावासिने नमः रजसा सृष्टिकर्ते ते सत्त्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै
नमस्ते ब्रह्म नायक विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानस निष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः। वक्रतुण्डाय धीराय चैकदन्ताय ते नमः। त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्मांडे मृत्युसंहीनो महाश्चर्यं कृतं विभो हते दैत्येऽधुना कृत्स्नं जगत्संतोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति। एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते संप्राप्ता विगतज्वराः कर्णौ संपीड्य गणपा चरणे शिरसो ध्वनिः मधुरः प्रकृतितस्तेस्तु तेन तुष्टो गजाननः। तानुवाच मदीयाय भक्ताः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवदभिर्नमनं यथा तेभ्योऽहं परमप्रीतो दास्यामि मनसि प्सिताम् एतादृशं प्रियं मे च मननं नात्र संशयः। एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवां मनुयः स्वस्थलं ययुः। देवर्षय ऊचुः नमस्ते गजवक्त्राय गजानन स्वरूपिणे पराशर सुतायैव वत्सलासु नवे नमः। व्यासभ्रात्रे शुकस्यैव पितृव्याय नमो नमः। अनादिगणनाथाय स्वानन्दावासिने नमः। रजसा सृष्टिकर्ते ते सत्त्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः। सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः। स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायकं विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानस निष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः। वक्रतुण्डाय धीराय चैकदन्ताय ते नमः। त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्मांडे मृत्युसंहीनो महाश्चर्यं कृतं विभो हते दैत्येऽधुना कृत्स्नं जगत्संतोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति। एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते संप्राप्ता विगतज्वराः कर्णौ संपीड्य गणपा चरणे शिरसो ध्वनिः मधुरः प्रकृतितस्तेस्तु तेन तुष्टो गजाननः। तानुवाच मदीयाय भक्ताः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवदभिर्नमनं यथा तेभ्योऽहं परमप्रीतो दास्यामि मनसि प्सिताम् एतादृशं प्रियं मे च मननं नात्र संशयः। एवमुक्त्वा सतान् सर्वान्
सिद्धि बुद्ध्यादि संयुतः अंतर दधे ततो देवां मनुयः स्वस्थलं ययुः। देवर्षय ऊचुः नमस्ते गजवक्त्राय गजानन स्वरूपिणे पराशर सुतायैव वत्सलासु नवे नमः। व्यासभ्रात्रे शुकस्यैव पितृव्याय नमो नमः। अनादिगणनाथाय स्वानन्दावासिने नमः। रजसा सृष्टिकर्ते ते सत्त्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः। सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः। स्वसंवेद्याय देवाय योगाय गणपाय च शांतिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायकं। विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानस निष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः। वक्रतुण्डाय धीराय चैकदन्ताय ते नमः। त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो। हते दैत्येऽधुना कृत्स्नं जगत्सन्तोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति। एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते सम्प्राप्ता विगतज्वराः। कर्णौ सम्पीड्य गणपां चरणे शिरसो ध्वनिः। मधुरः प्रकृतितस्तेस्तु तेन तुष्टो गजाननः। तानुवाच मदीयाय भक्ताः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवदभिर्नमनं यथा। तेभ्योऽहं परमप्रीतो दास्यामि मनसीप्सिताम्। एतादृशं प्रियं मे च मननं नात्र संशयः। एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादि संयुतः अन्तर्दधे ततो देवां मनुयः स्वस्थलं ययुः। देवर्षय ऊचुः नमस्ते गजवक्त्राय गजानन स्वरूपिणे पराशर सुतायैव वत्सलासु नवे नमः। व्यासभ्रात्रे शुकस्यैव पितृव्याय नमो नमः। अनादिगणनाथाय स्वानन्दावासिने नमः। रजसा सृष्टिकर्ते ते सत्त्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः। सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः। स्वसंवेद्याय देवाय योगाय गणपाय च शांतिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायकं। विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानस निष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः। वक्रतुण्डाय धीराय चैकदन्ताय ते नमः। त्वयायं निहतो दैत्यो गजनामा महाबलः
ब्रह्मांडे मृत्यु संहीनो महाश्चर्यं कृतं विभो हते दैत्ये धुना कृत्स्नं जगत् संतोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति। एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते संप्राप्ता विगतज्वराः कर्णौ संपीड्य गणपा चरणे शिरसो ध्वनिः मधुरः प्रकृतितस्तेस्तु तेन तुष्टो गजाननः तानुवाच मदीयाय भक्ताः परम भाविताः तैश्च नित्यं प्रकर्तव्यं भवदभिर्नमनं यथा तेभ्योऽहं परमप्रीतो दास्यामि मनसि प्सिताम् एतादृशं प्रियं मे च मननं नात्र संशयः। एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मनुयः स्वस्थलं ययुः। देवर्षय ऊचुः नमस्ते गजवक्त्राय गजानन स्वरूपिणे पराशर सुतायैव वत्सलासु नवे नमः। व्यासभ्रात्रे शुकस्यैव पितृव्याय नमो नमः। अनादिगणनाथाय स्वानन्दावासिने नमः। रजसा सृष्टिकर्ते ते सत्त्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः। सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः। स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायकं। विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः। वक्रतुण्डाय धीराय चैकदन्ताय ते नमः। त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाश्चर्यं कृतं विभो हते दैत्ये धुना कृत्स्नं जगत् संतोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति। एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते संप्राप्ता विगतज्वराः कर्णौ संपीड्य गणपा चरणे शिरसो ध्वनिः मधुरः प्रकृतितस्तेस्तु तेन तुष्टो गजाननः तानुवाच मदीयाय भक्ताः परम भाविताः तैश्च नित्यं प्रकर्तव्यं भवदभिर्नमनं यथा तेभ्योऽहं परमप्रीतो दास्यामि मनसि प्सिताम् एतादृशं प्रियं मे च मननं नात्र संशयः। एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मनुयः स्वस्थलं ययुः। देवर्षय ऊचुः नमस्ते गजवक्त्राय गजानन स्वरूपिणे पराशर सुतायैव वत्सलासु नवे नमः। व्यासभ्रात्रे शुकस्यैव पितृव्याय नमो नमः। अनादिगणनाथाय
स्वानंदावासिने नमः। रजसा सृष्टि करते ते सत्वतः पालकाय वै तमसा सर्वसंहर्त्रे गणेशाय नमो नमः। सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः। स्वसंवेद्याय देवाय योगाय गणपाय च शांतिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायकं। विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानस निष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः। वक्रतुण्डाय धीराय चैकदन्ताय ते नमः। त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्मांडे मृत्युसंहीनो महाश्चर्यं कृतं विभो। हते दैत्येऽधुना कृत्स्नं जगत्संतोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति। एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं ते संप्राप्ता विगतज्वराः। कर्णौ संपीड्य गणपां चरणे शिरसो ध्वनिः मधुरः प्रकृतितस्तैस्तु तेन तुष्टो गजाननः। तानुवाच मदीयाय भक्ताः परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवदभिर्नमनं यथा तेभ्योऽहं परमप्रीतो दास्यामि मनसीप्सिताम्। एतादृशं प्रियं मे च मननं नात्र संशयः। एवमुक्त्वा सतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मनुयः स्वस्थलं ययुः।